अग्रे गृह कार्यम किम् षष्टिसंवत्सराः एतेषां श्लोकानाम् अभ्यासः पुनः यान् यान् शब्दान् पठितवन्तः तान् शब्दान् सर्वम् अपि कण्ठस्थीकुर्वन्तु धातुरूपाणि लट् लङ् लोट् रूपाणि कण्ठस्थीकरणीयानि कथं तेषां उच्चारणम् अथवा रूपाणि कथं भवन्ति इति ज्ञातव्यम् पुनश्च पञ्चकक्ष्याः पाठाः अस्माभिः एतावता समापिताः तत्र इंटरमीडिएट असेसमेंट 1 इति कुर्मः कदा इति चेत् डिसेंबर 6 दिनांके भविष्यति पोर्शन किम किम इति चेत् द्वितीय पाठतः पंचम पाठ पर्यन्तम् लेसन 2 to 5 2 3 4 5 चत्वारः पाठाः पुनः शब्दाः पुनः धातवः यावन्तः शब्दाः पठिताः धातवः पठिताः तानि सर्वाणि अपि इदानीं केवलं गम धातोः लट्लकारम् अहं पठितवान् तर्हि लोट्लकारम् अहं न जानामि इति न वक्तव्यं लोट्लकारे कथं भवति इति द्रष्टव्यं तदपि ज्ञातव्यं पुनः कंठपाठार्थं प्रार्थना श्लोकाः पुनः षष्टि संवत्सराः आसन् ततः अपि प्रश्नाः भविष्यन्ति एतद्विषये पुनः एकः संदेशः प्रेष्यते परन्तु तावता भवन्तः अभ्यासं कुर्वन्तः भवन्तु इति वक्तुम् इच्छामि डिसेंबर 6 दिनांके तत्र पोर्टल मध्ये भवन्तः प्राप्नुवन्ति तावत् पर्यन्तं अभ्यासं कुर्वन्तु यदि रूपाणि न ज्ञातानि इति चेत् गम धातोः लट्लकारं जानामि अन्यत् न जानामि इति अस्ति चेत् अत्र लिंक दत्तम् अस्ति शब्द फॉर्म्स एंड वर्ब फॉर्म्स इति तद् लिंक एकवारं गत्वा पश्यन्तु दृष्ट्वा अभ्यासं कुर्वन्तु अस्तु प्रश्नान् एकवारं पश्यामि अस्तु उपदिशान् इति लोट्लकारः एव भव इति लोट्लकारः मध्यमपुरुषः एकवचनम् सत्यम् अनृतम् इत्यपि शक्यते पुत्रः इत्यस्य कुमारः इति न भवति किमर्थम् इति चेत् कौमार्यम् इति काचित् अवस्था यथा वयं जन्म प्राप्नुमः जननानन्तरं बाल्यावस्था कौमारावस्था इति यथा अवस्थाः तत्र उक्ताः तथा तत्र कुमारः इति पुत्रस्य पर्यायपदं भवितुं न शक्यते परिश्रमः यद् आङ्ग्लभाषायां एफर्ट् इति वदन्ति खलु सः एव कुरु मा कुरु कुरु इत्युक्ते यू शुड् डू दट् मा कुरु यू शुड् नाट् डू तत्र परनिन्दां परनिन्दां मा कुरु यू शुड् नाट् टाक् आर् गासिप् एनिबडि सत्कार्यं कुरु वी शुड् डू आल्वेस् गुड् वर्क् गुड् थिङ्ग्स् ओन्ली वी हेव् टु डू अमरः इति अमरकोशः इति ग्रन्थः तत्र सर्वेषां शब्दानां वयं पर्यायपदानि प्राप्तुं शक्नुमः केवलम् अमरः नास्ति अमरकोशः तत्र पुस्तके अमरः दत्तः इति कारणेन तथा दत्तम्
तिस्रः तिस्रः इति स्त्रीलिंगे त्रयः पुल्लिंगे त्रीणि इति नपुंसकलिंगे संख्यायाः लिंगभेदाः एकः एका एकम् द्वौ द्वे द्वयम् त्रयः तिस्रः त्रीणि चत्वारः चतस्रः चत्वारि अनन्तरं पञ्चम पञ्च इति संख्यातः सर्वेषु लिंगेषु अपि समानं भवति लोचनद्वय इति एकवचनं हे लोचनद्वय इति संबोधनमस्ति अर्हः इत्यस्य योग्यः इत्यपि शक्यते तत्र पूर्वस्यां कक्षायाम् उक्तं कदा अनुस्वारः लेखनीयः कदा अर्धमकारः लेखनीयः इति एतद्विषये पुनः अग्रिमकक्षायां वदामि जागृत्स्वप्नसुषुप्तावस्थाः ताः अवस्थाः भिन्नाः अत्र बाल्यावस्था इत्यादयः भिन्नाः भवन्ति अस्तु अभ्यासं कुर्वन्तः भवन्तु यदि प्रश्नाः सन्ति चेत् अत्र भवतां सन्देशं प्रेषयन्तु पुनः एकवारं सुरसरस्वतीसभां वयं सम्पर्कं कुर्मः भवन्तः अपि कुर्वन्तः भवन्तु तत्र केषाञ्चित् इतोपि समस्या वर्तते पृच्छामः अस्तु तर्हि कक्षां समापयामः सर्वेपि अभ्यासं कुर्वन्तः भवन्तु पुनर्मिलामः धन्यवादः